नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो नमः मंगलनीराजनदर्शयामि मंगलादानन्तरं शुद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं शुद्धा आगमनीयाभ्यो